श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डम् एकषष्टितमः सर्गः। ततो जाम्बवतो वाक्यम् अगृह्णन्त वनौकसः अङ्गदप्रमुखा वीराः हनुमांश्च महाकपिः प्रीतिमन्तः। ततः सर्वे वायुपुत्रस्पुरःसराः महेन्द्र अग्रात् समुत्पत्य पुप्लुवुः प्लवगर्षभाः मेरुमन्दरसङ्काशाः मत्ता इव महागजाः चादयन्त इव आकाशं महाकायाः महाबलाः सबाज्यमानं भूतैः तम् आत्मवन्तं महाबलं हनुमन्तं महावेगं वहन्त इव दृष्टिभिः राघवेच्च अर्थनिर्वृत्तिं कर्तुं च परमं यशः समादाय समृद्धार्थाः कर्मसिद्धिभिः उन्नताः प्रियाख्यानः उन्मुखाः सर्वे युद्ध अभिनन्दिनः सर्वे रामप्रीतिकारे निश्चितार्थाः मनस्विनः प्लवमानाः कम् आप्लुत्य ततस्ते काननौकसः नन्दनोपमम् आसेदुः वनं द्रुमशतायुधं यत्तत् मधुवनं नाम सुग्रीवस्य अभिरक्षितम् अदृश्यं सर्वभूतानां सर्वभूतमनोहरं यद्रक्षति महावीरः सदा दधिमुखः कपिः मातुलः कपिमुख्यस्य सुग्रीवस्य महात्मनः ते तद् वनम् उपागम्य बभूवुः परम उत्कटाः वानरेन्द्रस्य मनःकान्तं महावनं ततस्ते वानराः हृष्टाः दृष्ट्वा मधुवनं महत् कुमारम् अभ्ययाचन्त मधूनि मधुपिङ्गलाः ततः कुमारः तान् वृद्धान् जाम्बवत् प्रमुखान् कपीन् अनुमान्य ददौ तेषां निसर्गं मधुभक्षणे ते निसृष्टाः कुमारेण धीमता वालिसूनुना हरयः समपद्यन्त द्रुमान् मधुकर आकुलान् भक्षयन्तः सुगन्धीनि मूलानि च फलानि च जग्मुः प्रहर्षं ते सर्वे बभूवुश्च मदोत्कटाः ततश्च अनुमताः सर्वे सुसंहृष्टाः वनौकसः मुदिताश्च ततस्ते च प्रनृत्यन्ति ततस्ततः गायन्ति केचित् प्रहसन्ति केचित् नृत्यन्ति केचित् प्रणमन्ति केचित् पतन्ति केचित् प्रचरन्ति केचित् प्लवन्ति केचित् प्रलपन्ति केचित् परस्परं केचित् उपाश्रयन्ति परस्परं केचित् अतिब्रुवन्ति द्रुमाद्रुमं केचित् अभिद्रवन्ति क्षितौ नगाग्रात् निपतन्ति केचित् महीतलात् केचित् उदीर्णवेगाः महाद्रुम अग्राणि अभिसम्पतन्ति गायन्तमन्यः प्रहसन्नुपैति हसन्तमन्यः प्ररुदन्नुपैति तुदन्तम् अन्यः प्रणुदन् उपैति समाकुलं तत् कपिसैन्यमासीत् न च अत्र कश्चित् न बभूव मत्तः न च अत्र कश्चित् न बभूव दृप्तः ततो वनं तत्परिभक्ष्यमाणं द्रुमांश्च विध्वंसित पत्रपुष्पान् समीक्ष्य कोपात् दधिवक्त्रनामा निवारयामास कपींस्तान् सतैः प्रवृद्धैः परिभत्स्यमानः वनस्य गोप्ता हरिवृद्धवीरः चकार भूयः मतिमुग्रतेजा वनस्य रक्षां प्रति वानरेभ्यः उवाच कांश्चित् परुषाणि अभीतम् असक्तमन्यांश्च तलैर्जगान समेत्य कैश्चित् कलहं चकार तथैव साम्ना उपजगाम कांश्चेत् स तैः मदात् अप्रतिवार्य वेगैः बलाच्च तेन प्रतिवार्यमाणैः प्रदर्शने व्यक्तभयैः समेत्य प्रकृष्यते चापि अनवेक्ष्य दोषं नखैस्तुदन्तः दशनैर्दशन्तः तलैश्च पादैश्च समापयन्तः मदात् कपिं ते कपयः समन्तात् महावनं निर्विषयं च चक्रुः। इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे एकषष्टितमः सर्गः। श्री सीतारामाभ्यां नमः। द्विषष्टितमः सर्गः। तानुवाच हरिश्रेष्ठः हनुमान् वानरर्षभः अव्यग्रमनसः यूयं मधुसेवतवानराः अहम् आवर्जयिष्यामि युष्माकं परिपन्थिनः श्रुत्वा हनुमतः वाक्यं हरीणां प्रवर अङ्गदः प्रत्युवाच प्रसन्नात्मा पिबन्तु हरयः मधु अवश्यं कृतकार्यस्य वाक्यं हनुमतो मया अकार्यमपि कर्तव्यं किम् अङ्गं पुनरीदृशम् अङ्गदस्य मुखात् श्रुत्वा वचनं वानरर्षभाः साधु साधु इति संहृष्टाः वानराः प्रत्यपूजयन् पूजयित्वा अङ्गदं सर्वे वानराः वानरर्षभं
जग्मुहु मधुवनं यत्र नदी वेग इव द्रुमं ते प्रविष्टा मधुवनं पालान् आक्रम्य शक्तितः अतिसर्गाच्च पटवः दृष्ट्वा श्रुत्वा च मैथिलीं पपुः सर्वे मधु तथा रसवत् फलम् आददुः उत्पत्य च ततः सर्वे वनपालान् समागतान् ते ताडयन्तः शतशः सक्ता मधुवने तदा मधूनि द्रोणमात्राणि बाहुभिः परिगृह्यते पिबन्ति कपयः केचित् सङ्गशः तत्र हृष्टवत् घ्नन्ति स्म सहिताः सर्वे भक्षयन्ति तथा अपरे केचित् पीत्वा अपविद्यन्ति मधूनि मधुपिङ्गलाः मधूनि उच्छिष्टेन केचित् च जग्नुः अन्योन्यम् उत्कटाः अपरे वृक्षमूलेषु शाखा गृह्य व्यवस्थिताः अत्यर्थं च मदग्लानाः पर्णानि आस्तीर्य शेरते उन्मत्तवेगाः प्लवगाः मधुमत्ताश्च हृष्टवत् क्षिपन्ति अपि तथा अन्योन्यं स्खलन्ति च तथा अपरे केचित् स्वेडान् प्रकुर्वन्ति केचित् कूजन्ति हृष्टवत् हरयः मधुना मत्ताः केचित् सुप्ता महीतले दृष्टाः केचित् हसन्ति अन्ये केचित् कुर्वन्ति च इतरत् कृत्वा केचित् वदन्ति अन्ये केचित् बुध्यन्ति च इतरत् ये अपि अत्र मधुपालाः स्युः प्रेष्या दधिमुखस्य तु ते अपि तैः वानरैर्भीमैः प्रतिषिद्धाः दिशो गताः जानुभिश्च प्रगृष्टाश्च देवमार्गं च दर्शिताः अब्रुवन् परम उद्विग्नाः गत्वा दधिमुखं वचः हनुमता दत्तवरैः हतं मधुवनं बलात् वयं च जानुभिः गृष्टाः देवमार्गं च दर्शिताः तथा दधिमुखः क्रुद्धः वनपः तत्र वानरः हतं मधुवनं श्रुत्वा सान्त्वयामास तान् हरिर्येत आगच्छत गच्छामः वानरान् अतिदर्पितान् बलेन आवारयिष्यामि प्रभुञ्जानान् मधुत्तमं श्रुत्वा दधिमुखस्य इदं वचनं वानरर्षभाः पुनः वीराः मधुवनं तेन एव सहितायैः मध्ये च येषां दधिमुखः सुप्रगृह्य महातरुं सम् अभ्यधावन् वेगेन सर्वे ते च प्लवङ्गमाः ते शिलाः पादपांश्चैव पाषाणान् अपि वानराः गृहीत्वा अभ्यागमन् क्रुद्धाः यत्र ते कपिकुञ्जराः बलात् निवारयन्तश्च आसेदुः हरयः हरीन् सन्दष्ट ओष्ठपुटाः क्रुद्धाः भर्सयन्तः मुहुर्मुहुः अथ दृष्ट्वा दधिमुखं क्रुद्धं वानरपुङ्गवाः अभ्यधावन्त वेगेन हनूमत् प्रमुखाः तदा सवृक्षं तं महाबाहुम् आपतन्तं महाबलं वेगवन्तं विजग्राह बाहुभ्यां कुपितो अङ्गदः बदान्धः न कृपां चक्रे आर्यकः अयं मम इति सः अथ एनं निष्पिपेश आशु वेगेन वसुधातले स भग्नबाहुरुमुखः विह्वलः शोणित उच्छितः प्रमुमोह महावीरः मुहूर्तं कपिकुञ्जरः स कथञ्चित् विमुक्तः तैः वानरैः वानरर्षभः उवाच एकान्तम् आगत्य स्वान् भृत्यान् सम् उपागतान् आगच्छत गच्छामः भर्तानः यत्र वानरः सुग्रीवः विपुलग्रीवः सह रामेण तिष्ठति सर्वं च एव अङ्गदे दोषं श्रावयिष्यामि पार्थिवे अमर्षि वचनं श्रुत्वा घातयिष्यति वानरान् इष्टं मधुवनं हि एतत् सुग्रीवस्य महात्मनः पितृपैतामहं दिव्यं देवैरपि दुरासदं स वानरान् इमान् सर्वान् मधुलुब्धान् गत आयुषः घातयिष्यति दण्डेन सुग्रीवः स सुहृज्जनान् वद्याहि एते दुरात्मानः नृप आज्ञापरिपन्थिनः अमर्षप्रभवः रोषः सफलः मे भविष्यति एवमुक्त्वा दधिमुखः वनपालान् महाबलः जगाम सहसा उत्पत्य वनपालैः समन्वितः निमेषान्तरमात्रेण सहि प्राप्तः वनालयः सहस्रांशुसुतः धीमान् सुग्रीवः यत्र वानरः रामं च लक्ष्मणं चैव दृष्ट्वा सुग्रीवमेव च समप्रतिष्ठां जगतीम् आकाशात् निपपातः स निपत्य महावीरः सर्वैः तैः परिवारितः हरिः दधिमुखः पालैः पालानां परमेश्वरः स दीनवदनः भूत्वा कृत्वा शिरसि च अञ्जलिं सुग्रीवस्य आशु तौ मूर्ध्ना चरणौ प्रत्यपीडयत् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 2षष्टितमः सर्गः सीतारामाभ्यां नमः। 3षष्टितमः सर्गः ततो मूर्ध्ना निपतितं वानरं वानरर्षभः दृष्ट्वा एव उद्विग्नहृदयः वाक्यमेतदुवाचः उत्तिष्ठ उत्तिष्ठ कस्मात् त्वं पादयोः पतितो मम अभयं ते प्रदास्यामि सत्यमेव अभिधीयतां किं सम्भ्रमात् हितं कृष्णं ब्रूहि यत् वक्तुमर्हसि कच्चित् मधुवने स्वस्ति श्रोतुमिच्छामि वानर
स सम् आश्वासिते तः तेन सुग्रीवेण महात्मना उत्थाय स महाप्राज्ञः वाक्यं दधिमुखः अब्रवीत्। नैव ऋक्षरजसा राजन् न त्वया न च वालिना वनं निःसृष्टपूर्वं ते नाशितं तत्तु वानरैः न्यवारयम् अहं सर्वान् सखैभिः वनर्चारिभिः अचिन्तयित्वा मां हृष्टाः भक्षयन्ति पिबन्ति च येभिः प्रदर्शनायां च वारितं वनपालकैः ममापि अचिन्तयन् देव भक्षयन्ति वनौकसः शिष्टम् अत्र अपविद्यन्ति भक्षयन्ति तदा अपरे निवार्यमाणाः ते सर्वे भ्रुकुटिं दर्शयन्ति हि इमे हि संरब्धतराः तदा तैः सम्प्रदर्शिताः निवार्यन्ते वनात् तस्मात् क्रुद्धैः वानरपुङ्गवैः ततस्तैः बहुभिः वीरैः वानरैः वानरषभाः संरक्तनयनैः क्रोधात् हरयः सम्प्रदर्शिताः पाणिभिः निहताः केचित् जानुभिः आहताः प्रकृष्टाश्च तदा कामं देवमार्गं च दर्शिताः एवमेते हताः शूराः त्वयि तिष्ठति भर्तरि कृष्णं मधुवनं चैव प्रकामं तैश्च भक्ष्यते। एवं विज्ञाप्यमानं तं सुग्रीवं वानरषभम् अपृच्छत तं महाप्राज्ञः लक्ष्मण परवीरः किम् अयं वानरः राजन् वनपः प्रत्युपस्थितः किं च अर्थम् अभिनिर्दिश्य दुःखितः वाक्यमब्रवीत्। एवमुक्तस्तु सुग्रीवः लक्ष्मणेन महात्मना लक्ष्मणं प्रत्युवाच इदं वाक्यं वाक्यविशारदः आर्य लक्ष्मण सम्प्राह वीरः दधिमुखः कपिः अंगदप्रमुखैर्वीरैः भक्षितं मधु वानरैः न येषाम् अकृतकार्याणाम् ईदृशः स्यात् व्यतिक्रमः वनं यद् अपिपन्नाः ते साधितं कर्म तद्ध्रुवं वारयन्तः भृशं प्राप्ताः पालाः जानुभिः आहताः तथा न गणितः च अयं कपिः दधिमुखः बली पतिर्हि मम वनस्य अयम् अस्माभिः स्थापितः स्वयं द्रष्टा देवी न सन्देहः न च अन्येन हनुमता न हि अन्यः साधने हेतुः कर्मणो अस्य हनुमतः कार्यसिद्धिः हनुमती मतिश्च हरिपुङ्गवे व्यवसायश्च वीर्यं च श्रुतं चापि प्रतिष्ठितं जाम्बवानेत्र नेता स्याद् अंगदश्च महाबलः हनुमांश्चापि अधिष्ठाता न तत्र गतिरन्यथा अंगदप्रमुखैर्वीरैः हतं मधुवनं किल विचित्य दक्षिणम् आशाम् आगतैः हरिपुङ्गवैः आगतैश्च अप्रदृश्यं तद् हतं मधुवनं हि तैः दर्शितं च वनं कृष्णम् उपयुक्तं तु वानरैः पातिता वनपालाः ते तदा जानुभिः आहताः। एतदर्थम् अयं प्राप्तः वक्तुं मधुरवाक् इह नाम्ना दधिमुखः नाम हरिः प्रख्यातविक्रमः दृष्टा सीता महाबाहो सौमित्रे पश्य तत्त्वतः अभिगम्य यथा सर्वे पिबन्ति मधुवानराः न चापि अदृष्ट्वा वैदेहीं विश्रुताः पुरुषशभ वनं दत्तवरं दिव्यं दर्शयेयुः वनौकसः ततः प्रकृष्टः धर्मात्मा लक्ष्मणः सह राघवः श्रुत्वा कर्णसुकाम्वाणीं सुग्रीववदनाच्युतां प्राहृष्यत भृशं रामः लक्ष्मणश्च महायशाः श्रुत्वा दधिमुखस्य एवं सुग्रीवस्तु प्रहृष्य च वनपालं पुनर्वाक्यं सुग्रीवः प्रत्यभाषत प्रीतो अस्मि सो अहं यदुक्तं वनं तैः कृतकर्मभिः दर्शितं मर्शनीयं च चेष्टितं कृतकर्मणां गच्छ शीघ्रं मधुवनं संरक्षस्व त्वमेव हि शीघ्रं प्रेषय सर्वांस्तान् हनुमत् प्रमुखान् कपीन् इच्छामि शीघ्रं हनुमत्प्रदानान् शाकामृगांस्तान् मृगराजदर्पान् प्रष्टुं कृतार्थान् सह राघवाभ्यां श्रोतुं च सीतादिगमे प्रयत्नं प्रीतिस्फीत अच्छौ सम्प्रहृष्टौ कुमारौ दृष्ट्वा सिद्धार्थौ वानराणां च राजा अङ्गैः प्रहृष्टैः कार्यसिद्धिं विदित्वा बाह्वोः आसन्नाम् अतिमात्रं ननन्द। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे 3षष्टितमः सर्गः। सीतारामाभ्यां नमः। चतुष्षष्टितमः सर्गः। सुग्रीवेण एव मुक्तस्तु हृष्टः दधिमुखः कपिः राघवं लक्ष्मणं चैव सुग्रीवं च अभ्यवादयत्। स प्रणम्य च सुग्रीवं राघवौ च महाबलौ वानरैः सहितः शूरैः दिवमेव उत्पपातः। न यथैव आगतः पूर्वं तथैव त्वरितं गतः निपत्य गगनात् भूमौ तद्वनं प्रविवेशः। स प्रविष्टः मधुवनं ददर्श हरियूतपान् विमदान् उद्धतान् सर्वान्
मेघमानान् मधुदकं स तान् उपागमत् वीरः बद्ध्वा करपुटाञ्जलिम् उवाच वचनं श्लक्ष्णम् इदं हृष्टवत् अङ्गदं सौम्य रोषो न कर्तव्यः यद् एभिः परिवारणम् अज्ञानात् रक्षिभिः क्रोधात् भवन्तः प्रतिषेधिताः श्रान्तः दूरात् अनुप्राप्तः भक्षयस्व स्वकं मधु युवराजस्त्वम् ईशश्च वनस्य अस्य महाबल मौर्ख्यात् पूर्वं कृतो रोषः तद् भवान् शन्तुमर्हसि यथैव हि पिता ते अभूत् पूर्वं हरिगणेश्वरः तथा त्वम् अपि सुग्रीवः न अन्यस्तु हरिसत्तम आख्यातं हि मया गत्वा पितृव्यस्य तव अनग इह उपयानं सर्वेषाम् एतेषां वनचारिणां भवद् आगमनं श्रुत्वा सह एभिः वनचारिभिः प्रहृष्टः न तु रुष्टः असौ वनं श्रुत्वा प्रदर्शितं प्रहृष्टः मां पितृव्यः ते सुग्रीवः वानरेश्वरः शीघ्रं प्रेषय सर्वांस्तान् इति होवाच पार्थिवः श्रुत्वा दधिमुखस्य एतत् वसनं श्लक्ष्णम् अङ्गदः अब्रवीतान् हरिश्रेष्ठः वाक्यं वाक्यविशारदः शङ्के श्रुतो अयं वृत्तान्तः रामेण हरियूतपाः अयं च हर्षाद् आख्यादि तेन जानामि हेतुना तत्क्षमं न इह नः स्थातुं कृते कार्ये परन्तपाः पीत्वा मधु यथा कामं विक्रान्ताः वनचारिणः किं शेषं गमनं तत्र सुग्रीवः यत्र वानरः सर्वे यथा मां वक्ष्यन्ति ममे समेत्य हरिपुङ्गवाः तथा अस्मि कर्ता कर्तव्ये भवद्भिः परवानहं न आज्ञापयितुम् ईशो अहं युवराजो अस्मि यद्यपि अयुक्तं कृतकर्माणः यूयं दर्शयितुं बलात् ब्रुवत अङ्गदस्य एवं श्रुत्वा वचनम् उत्तमं प्रहृष्टमनसः वाक्यम् इदम् ऊचुः वनौकसः एवं वक्ष्यति को राजन् प्रभुः सन् वानरर्षभ ऐश्वर्यमदमत्तः हि सर्वे अहमिति मन्यते तव च इदं सुसदृशं वाक्यं न अन्यस्य कस्यचित् सन्नतिर्हि तव आख्याति भविष्यत् शुभयोग्यतां सर्वे वयमपि प्राप्ताः तत्र गन्तुं कृतक्षणाः स यत्र हरिवीराणां सुग्रीवः पतिः अव्ययः त्वया हि अनुक्तैः हरिभिः न एव शक्यं पदात्पदं क्वचित् गन्तुं हरिश्रेष्ठ ब्रूमः सत्यमिदं तु ते एवं तु वदतां तेषाम् अङ्गदः प्रत्यभाषत साधु गच्छाम इत्युक्त्वा कम् उत्पेतुः महाबलाः उत्पतन्तम् अनुत्पेतुः सर्वे ते हरियूतपाः कृत्वा आकाशं निराकाशं यन्त्रोक्षिप्ता इव उपलाः अङ्गदं पुरतः कृत्वा हनुमन्तं च वानरं ते अम्बरं सहसा उत्पत्य वेगवन्तः प्लवङ्गमाः विनदन्तः महानादं घना वातईरिता यथा अङ्गदेशम् अनुप्राप्ते सुग्रीवः वानरेश्वरः उवाच शोकसन्तप्तं रामं कमललोचनं समाश्वसिः भद्रं ते दृष्टा देवीति देवी न संशयः न आगन्तुमिह शक्यं तैः अतीतसमयैः इह अङ्गदस्य प्रहर्षाच्च जानामि शुभदर्शन न मत्सकाशम् आगच्छेत् कृत्ये हि विनिपातिते युवराजः महाबाहुः प्लवताम् अङ्गदः वरः यद्यपि कृतकृत्यानाम् ईदृशः स्यात् उपक्रमः भवेत् तो दीनवदनः भ्रान्तविप्लुतमानसः पितुपैतामहं च एतत् पूर्वकैः अभिरक्षितं न मे मधुवनं हन्यात् अदृष्ट्वा जनकात्मजां कौसल्या सुप्रजा राम समाश्वसिः सुव्रत दृष्टा देवी न सन्देहः न च अन्येन हनुमता न हि अन्यः कर्मणः हेतुः साधने अस्य हनुमतः हनुमति इह सिद्धिश्च मतिश्च मतिसत्तम व्यवसायश्च शौर्यं च श्रुतं चापि प्रतिष्ठितं जाम्बवान् यत्र नेता स्यात् अङ्गदश्च हरीश्वरः हनुमान् चापि अधिष्ठाता न तत्र गतिरन्यथा मा भूः चिन्ता समायुक्तः सम्प्रति अमितविक्रम यदा हि दर्पित उदग्राः सङ्गताः काननौकसः न येषाम् अकृतकार्याणाम् ईदृशः स्यात् उपक्रमः वनभङ्गेन जानामि मधूनां भक्षणेन च ततः किलिकिला शब्दं शुश्राव सन्नम् अम्बरे हनुमत्कर्म दृप्तानां नदतां काननौकसां किष्किन्धाम् उपयातानां सिद्धिं कथयताम् इव ततः श्रुत्वा निनादं तं कपीनां कपिसत्तमः आयत अञ्जलितलाङ्गूलः सो अभवत् हृष्टमानसः आजग्मुः ते अपि हरयः रामदर्शनकाङ्क्षिणः अङ्गदं पुरतः कृत्वा हनुमन्तं च वानरं ते अङ्गदप्रमुखा वीराः प्रकृष्टाश्च मुदान्विताः निपेतुः हरिराजस्य समीपे राघवस्य च हनुमांश महाबाहुः प्रणम्य शिरसा ततः नियताम् अक्षतां देवीं राघवस्य निवेदयत्
दृष्टा देवी इति हनुमत् वदनात् अमृतोपमम् आकर्ण्य वचनं रामः हर्षम् आप स लक्ष्मणः निश्चितार्थं ततस्तस्मिन् सुग्रीवं पवनात्मजे लक्ष्मणः प्रीतिमान् प्रीतं बहुमानात् अवैक्षत प्रीत्या च परया उपेतः राघवः परवीरः बहुमानेन महता हनुमन्तम् अवैक्षत। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे चतुष्षष्टितमः सर्गः। सीतारामाभ्यां नमः। पञ्चषष्टितमः सर्गः। ततः प्रस्रवणं शैलं ते गत्वा चित्रकाननं प्रणम्य शिरसा रामं लक्ष्मणं च महाबलं युवराजं पुरस्कृत्य सुग्रीवम् अभिवाद्य च प्रवृत्तिम् अथ सीतायाः वक्तुम् उपचक्रमुः। रावण अन्तःपुरे रोदं राक्षसीभिश्च तर्जनं रामे सम् अनुरागं च यथा च नियमः कृतः। एतदाख्यायते सर्वे हरयः रामसन्निधौ। वैदेहीम् अक्षतां श्रुत्वा रामस्तु उत्तरमब्रवीत् क्व सीता वर्तते देवी कथं च मयि वर्तते एतत् मे सर्वमाख्यात। वैदेहीं प्रति वानराः रामस्य गदितं श्रुत्वा हरयः रामसन्निधौ चोदयन्ति हनुमन्तं सीता वृत्तान्तकोविदं श्रुत्वा तु वचनं तेषां हनुमान् मारुतात्मजः प्रणम्य शिरसा देव्यै सीतायै तां दिशं प्रति उवाच वाक्यज्ञः सीताया दर्शनं यथा तं मणिं काञ्चनं दिव्यं दीप्यमानं स्वतेजसा दत्त्वा रामाय हनुमान् ततः प्राञ्जलिरब्रवीत् समुद्रं लङ्घयित्वा अहं शतयोजनमायतम् अगच्छं जानकीं सीतां मार्गमाणः दिदृक्षया तत्र लङ्का इति नगरी रावणस्य दुरात्मनः दक्षिणस्य समुद्रस्य तीरे वसति दक्षिणे तत्र सीता मया दृष्टा रावणान्तःपुरे सति त्वयि सन्न्यस्य जीवन्ति राम मनोरथं दृष्टा मे राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः राक्षसीभिः विरूपाभिः रक्षिता प्रमदावने दुःखमापद्यते देवी त्वया वीर सुख उचिता रावणान्तःपुरे रुद्धा राक्षसीभिः सुरक्षिता एकवेणी दरादीना त्वयि चिन्तापरायणा अधश्रया विवर्णाङ्गी पद्मिनीव हिमागमे रावणात् विनिवृत्तार्था मर्तव्यकृतनिश्चया देवी कथञ्चित् काकुस्थ त्वन्मना मार्गिता मया इक्ष्वाकु वंशविख्यातिं शनैः कीर्तयताम् अनग सा मया नरशार्दूल शनैः विश्वासिता ततः सम्भाषिता देवी सर्वमर्थं च दर्शिता रामसुग्रीवसख्यं च श्रुत्वा हर्षमुपागता नियतः समुदाचारः भक्तिश्च अस्याः सदा त्वयि एवं मया महाभाग दृष्टा जनकनन्दिनी उग्रेण तपसा युक्ता त्वद्भक्त्या पुरुषशव अभिज्ञानं च मे दत्तं यथा वृत्तं तव अन्तिके चित्रकूटे महाप्राज्ञा वायसम्प्रति राघव विज्ञाप्यः पुनरपि एष रामः वायुसुतत्वया अखिलेन यथा दृष्टिम् इति मामाह जानकी अयं च अस्मै प्रदातव्यः यत्नात् सुपरिरक्षितः ब्रुवता वचनानि एवं सुग्रीवस्य उपशृण्वतः एष चूडामणिः श्रीमान् मया ते यत्नरक्षितः मनःशिलायाः तिलकं तत् स्मरस्व इति च अब्रवीत् एष निर्यातितः श्रीमान् मया ते वारिसम्भवः येनं दृष्ट्वा प्रमोदिष्ये व्यसने त्वामिव अनग जीवितं धारयिष्यामि मासं दशरथात्मज ऊर्ध्वं मासात् न जीवेयं रक्षसां वशमागता इति माम् अब्रवीत् सीता कृशाङ्गी धर्मचारिणी रावण अन्तःपुरे रुद्धा मृगीव उत्फुल्ललोचना एतदेव मया आख्यातं सर्वं राघव यद्यथा सर्वथा सागरजले सन्तारः प्रविधीयताम् तौ जात आश्वासौ राजपुत्रौ विदित्वा तच्च अभिज्ञानं राघवाय प्रदाय देव्या च आख्यातं सर्वमेव आनुपूर्व्यात् वाचा सम्पूर्णं वायुपुत्रः शशंस। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे पञ्चषष्टितमः सर्गः। सीतारामाभ्यां नमः। षट्षष्टितमः सर्गः। एवमुक्तः हनुमता रामो दशरथात्मजः तं मणिं हृदये कृत्वा रुरोध सह लक्ष्मणः तं तु दृष्ट्वा मणिश्रेष्ठं राघवः शोककर्षितः नेत्राभ्यामश्रुपूर्णाभ्यां सुग्रीवम् इदमब्रवीत् यथा एव धेनुः स्रवति स्नेहात् वत्सस्य वत्सला तथा ममापि हृदयं मणिश्रेष्ठस्य दर्शनात् मणिरत्नम् इदं दत्तं वैदेह्याः श्वशुरेण मे वधूकाले यथा बद्धम् अधिकं मूर्ध्नि शोभते अयं हि जलसम्भूतः मणिः प्रवरपूजितः यज्ञे परमतुष्टेन दत्तः शक्रेण धीमता इमं दृष्ट्वा मणिश्रेष्ठं तथा तातस्य दर्शनम् अद्य अस्मि अवगतः सौम्य वैदेहस्य तथा विभोः अयं हि शोभते तस्याः प्रियाया मूर्ध्नि मेर्मणिः अद्यास्य दर्शनेन अहं
प्राप्तां तामिव चिन्तये। किम् आह सीता वैदेही ब्रूहि सौम्या पुनः पुनः। परासुम् इव तोयेन सिञ्चन्ति वाक्यवारिणा। ईतस्तु किं दुःखतरं यद् इमं वारिसम्भवं। मणिं पश्यामि सौमित्रे वैदेहीम् आगतां विना। चिरं जीवति वैदेही यदि मासं धरिष्यति। क्षणं वीर न जीवेयं विना ताम् असिते क्षणां। नय मामपि तं देशं यत्र द्रष्टा मम प्रिया। न तिष्ठेयं क्षणमपि प्रवृत्तिम् उपलभ्य च। कथं सा मम शुश्रोणि बीरुः सती तदा भयावहानां घोराणां मध्ये तिष्ठति राक्षसां। शारदस्तिमिर उन्मुक्तः नूनं चन्द्रैव अम्बुदैः आवृतः वदनं तस्याः न विराजति साम्प्रतं। किमाह सीता हनुमन् तत्त्वतः कथयस्व मे। एतेन खलु जीविष्ये भेषजेन आतुरः यथा मधुर आलापा। किम् आह मम भामिनी मद्विहीना वरारोहा। हनुमन् कथयस्व मे दुःखतरं प्राप्य कथं जीवति जानकी। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे षट्षष्टितमः सर्गः। सीतारामाभ्यां नमः। सप्तषष्टितमः सर्गः। एवमुक्तस्तु हनुमान् राघवेण महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे। इदम् उक्तवती देवी जानकी पुरुषर्षभ पूर्ववृत्तम् अभिज्ञानं चित्रकूटे यथा ततं। सुखसुप्ता त्वया सार्धं जानकी पूर्वमुत्थिता। वायसः सहसा उत्पत्य विदधार स्तनान्तरं। पर्यायेण च सुप्तः त्वं देवी अङ्के भरताग्रज। पुनश्च किल पक्षी स देव्याः जनयति व्यथा। ततः उपागम्य विदधार वृषं किल। ततस्त्वं बोधितः तस्याः शोणितेन स्वम् उक्षितः। वायसेन च तेन एवं सततं बाध्यमानया बोधितः किल देव्या त्वं सुखसुप्तः परन्तप। तां च दृष्ट्वा महाबाहो दारुतां च स्तनान्तरे आशीविषयव क्रुद्धः। ततो वाक्यं त्वम् ऊचिवान् नखाग्रैः केन ते बीरु दारितं वै स्तनान्तरं। क्रीडति स रोषेण पञ्चवक्त्रेण भोगिना। निरीक्षमाणः सहसा वायसं समुदैक्षताः नखैः स रुधिरैः तीक्ष्णैः तामेव अभिमुखं स्थितं। सुतखिल स शक्रस्य वायसः पतताम्बरः दरान्तरगतः। शीघ्रं पवनस्य गतौ समः। ततस्तस्मिन् महाबाहो कोपसंवर्धित ईक्षणः। वायसे त्वं व्यदाः क्रूरां मतिमताम्बर। स दर्भसंस्तरात् गृह्य ब्रह्मास्त्रेण न्ययोजयः। स दीप्त इव कालाग्निः जज्वाल अभिमुखं खगं। स त्वं प्रदीप्तं चिक्षेप दर्भं तं वायसं प्रति। ततस्तु वायसं दीप्तः स दर्भः अनुजगामः। भीतैश्च सम्परित्यक्तः सुरैः सर्वैश्च वायसः। त्रिलोकान् सम्परिष्क्रम्य त्रातारं न अधिगच्छति। पुनरपि आगतः तत्र त्वत्सकाशम् अरिन्दम। त्वं तं निपतितं भूमौ शरण्यः शरणागतं वदार्हम् अपि काकुस्थ कृपया परिपालयः। मोघम् अस्त्रं च न शक्यं तो कर्तुम् इत्येव राघव। भवान् तस्य अक्षि काकस्य हिनस्ति स्म स दक्षिणं। राम त्वां न च नमस्कृत्य राज्ञः दशरथस्य च विसृष्टस्तु तदा काकः प्रतिपेदे स्वम् आलयम्। एवम् अस्त्रविदां श्रेष्ठः सत्त्ववान् शीलवान् अपि। किमर्थम् अस्त्रं रक्षसु न योजयसि राघव। न दानवा न गन्धर्वाः न असुरा न मरुद्गणाः तव राम रणे शक्ताः तथा प्रतिसमासितुं। तव वीर्यवतः कश्चित् मयि यदि अस्ति सम्भ्रमः। क्षिप्रं सुनिश्चितैः बाणैः हन्यतां युधि रावणः। भ्रातुरादेशम् आज्ञाय लक्ष्मणः वा परन्तपः। स किमर्थं नरवरः न मां रक्षति राघवः। शक्तौ तौ पुरुषव्याघ्रौ वायु अग्निसमतेजसौ। सुराणामपि दुर्दर्शौ किम् अर्थं माम् उपेक्षतः। ममैव दुष्कृतं किञ्चित् महदस्ति न संशयः। समर्थौ सहितौ यन्मां न रक्षेते परन्तपौ। वेदवैदेह्या वचनं श्रुत्वा करुणं साधुभाषितं। पुनरपि अहम् आर्यां तामिदं वचनम् अब्रुवम्। त्वच्छोकविमुखः रामः देवी सत्येन ते शपे। रामे दुःख अभिभूते च लक्ष्मणः परितप्यते। कथञ्चिद्भवति दृष्टा न कालः परिशोचितम्। अस्मिन् मुहूर्ते दुःखानाम् अन्तं द्रक्ष्यसि भामिनी। तौ उभौ नरशार्दूलौ राजपुत्रौ परन्तपौ। त्वद्दर्शनकृत उत्साहौ लङ्कां भस्मीकरिष्यतः। कृत्वा च समरे रौद्रं रावणं सह बान्धवं। राघवः त्वां वरारोहे स्वपुरीं नयिता ध्रुवं। यत्तु रामः विजानीयात् अभिज्ञानम् अनिन्दिते। प्रीतिसञ्जननं तस्य प्रदातुं तत् त्वम् अर्हसि। सा अभिवीक्ष्य दिशः सर्वा वेणी उद्ग्रन्थनम् उत्तमम्। मुक्त्वा
वस्त्रात् ददौ मह्यं मणिमेतं महाबल प्रतिगृह्य मणिं दौर्भ्यां तव हेतो रघुप्रिय शिरसा सम्प्रणम्य येनाम् अहम् आगमने त्वरे गमने तु कृत उत्साहम् अवेक्ष्य वरवर्णिनि विवर्धमानं च हि मामुवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पगद्गदभाषिणी मम उत्पतनसम्भ्रान्ता शोकवेगसमाहता मामुवाच ततः सीता स भाग्यो असि महाकपे यद्रक्षेसि महाबाहुं रामं कमललोचनं लक्ष्मणं च महाबाहुं देवरं च मे यशस्विनं सीतयापि एवमुक्तः अहम् अब्रुवं मैथिलीं तथा पृष्ठमारोह मे देवी क्षिप्रं जनकनन्दिनी यावत् ते दर्शयामि अद्य स सुग्रीवं स लक्ष्मणं राघवं च महाभागे भर्तारम् असिते क्षणे सा अब्रवीत् मां ततो देवी न एष धर्मो महाकपे यत्ते पृष्ठं सिषेवे अहं स्ववशा हरिपुङ्गव पुरा च यदहं वीरस्पृष्टा गात्रेषु रक्षसा तत्र अहं किं करिष्यामि कालेन उपनिपीडिता गच्छत्वं कपि शार्दूल यत्र तौ नृपतेः सुतौ इत्येवं सा समासम् आभाष्य भूयः सन्देष्टुम् आस्थिता हनुमन्सिंहसंकाशौ तौ उभौ रामलक्ष्मणौ सुग्रीवं च सह अमात्यं सर्वान् ब्रूयाः अनामयं यथा च स महाबाहुः मां तारयति राघवः अस्मात् दुःख अम्बुसम्रोधात् तत्त्वाम् आख्यातुम् अर्हसि इदं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभत्सनं च ब्रूयास्तु रामस्य गतः समीपं शिवश्च ते अद्वास्तु हरिप्रवीर एतत्तव आर्या नृपसंयता स सीता वचः प्राह विषादपूर्वम् एतच्च बुद्ध्वा गदितं यदा त्वं श्रद्धत्स्व सीतां कुशलां समग्राम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे सप्तषष्टितमः सर्गः। सीतारामाभ्यां नमः। अष्टषष्टितमः सर्गः। अथ अहम् उत्तरं देव्याः पुनरुक्तः स सम्भ्रमं तव स्नेहात् नरव्याघ्र सौहार्दात् अनुमान्यव च एवं बहुविधं वाच्यः रामः दाशरथिः त्वया यथा मां प्राप्नुयात् शीघ्रं हत्वा रावणमाहवे यदि वा मन्यसे वीर वस एक अहम् अरिन्दम कस्मिंश्चित् संवृते देशे विश्रान्तः श्वः गमिष्यसि मम चापि अल्पभाग्यायाः सान्निध्यात् तव वानर अस्य शोकविपाकस्य मुहूर्तं स्यात् विमोक्षणम् गते हि त्वयि विक्रान्ते पुनरागमनाय च वै प्राणानाम् अपि सन्देहः मम स्यात् न अत्र संशयः तव अदर्शनजः शोकः भूयो मां परितापयेत् दुःखात् पराभूतां दुर्गतां दुःखभागिनीम् अयं च वीर सन्देहः तिष्ठतीव मम अग्रतः सुमहान् त्वत्सहायेषु हर्यरुक्षेषु हरीश्वर कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हरिरुक्षसैन्यानि तौ वा नरवरात्मजौ त्रयाणामेव भूतानां सागरस्य अस्य लङ्घने शक्तिः स्यात् वैनतेयस्य वायोः वा तव च अनग तद् अस्मिन् कार्यनिर्योगे वीरैः एवं दुरतिक्रमे किं पश्यसि समाधानं ब्रूहि कार्यविदाम्बर कामम् अस्य त्वम् एव एकः कार्यस्य परिसाधने पर्याप्तः परवीरग्न यशस्यस्ते बलोदयः बलैः समग्रैः यदि मां हत्वा रावणमाहवे विजयी स्वपुरीं रामः नये तत् स्यात् यशस्करं यथा अहं तस्य वीरस्य वनात् उपधिना हृता रक्षसा तद्भयात्येव तथा न अर्हति राघवः बलैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः मां नयेति काकुत्स्थः तत् तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवति आहवशूरस्य तथा त्वम् उपपादय तत् अर्थोपहितं वाक्यं प्रश्रितं हेतुसंहितं निशम्य अहं ततश्शेषं वाक्यमुत्तरमब्रवम् देवी हर्यरुच्च सैन्यानाम् ईश्वरः प्लवताम्बरः सुग्रीवः सत्त्वसम्पन्नः त्वदर्थे कृतनिश्चयः तस्य विक्रमसम्पन्नाः सत्त्ववन्तः महाबलाः मनस्सङ्कल्पसदृशाः निदेशे हरयः स्थिताः येषां न उपरि न अधस्तात् न तिर्यक् सज्जते गतिः न च कर्मसु सीदन्ति महत्सु अमिततेजसः असकृत् तैः महाभागैः वानरैर्बलसंयुतैः प्रदक्षिणीकृता भूमिः वायुमार्ग अनुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवरः कश्चित् न अस्ति सुग्रीवसन्निधौ अहं तावत् इह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टाः प्रेष्यन्ते हि इतरे जनाः तत् अलं परितापेन देवी मन्युः
अपैतु ते एक उत्पातेन ते लङ्कां येष्यन्ति हरियुतपाः मम पृष्ठगतौ तौ च चन्द्रसूर्य इव उदितौ त्वत्सकाशं महाभागे नृसिंहौ वा आगमिष्यतः हरिग्रं सिंहसङ्काशं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्मन्तं लङ्काद्वारम् उपागतं नखदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलय सानुषु नर्दतां कपिमुख्यानां नचिरात् श्रोष्यसे स्वनं निवृत्तवनवासं च त्वया सार्धम् अरिन्दमम् अभिषिक्तम् अयोध्यायां क्षिप्रं द्रक्ष्यसि राघवं ततो मया वाग्भिः अदीनभाषिणी शिवाभिः इष्टाभिः अभिप्रसादिता उवाह शान्तिं मम मैथिलात्मजा तव अतिशोकेन तथा अतिपीडिता। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे अष्टषष्टितमः सर्गः। सीतारामाभ्यां नमः। वीरधीराञ्जनेयमूर्ति की जय। सुन्दरकाण्डं सम्पूर्णम्।